अयि देववाणी समुपासकाः प्रियाः श्रोतारः, भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। आकाशवाण्याः संस्कृत साप्ताहिकीति श्रव्य संस्कृत पत्रिकायाः नूतनम् अङ्कम् आदाय उपस्थितः अस्मि अहम् दिव्यानन्द झा। प्रियाः श्रोतारः, जगति कीदृशः भक्तः श्रेष्ठः एतस्य प्रश्नस्य उत्तरं जानीमः अधुना सुभाषितमुखेन। तच्च सुमधुरेण स्वरेण प्रस्तौति मम सहयोगिनी लता। सर्वभूतेषु यः पश्येत् भगवद्भावमात्मनः भूतानि भगवत्यात्मन्येष भागवतोत्तमः। सबसे अच्छा भक्त वही है जो सभी प्राणियों में भगवान को देखने और भगवान में सभी प्राणियों को देखने में सक्षम है। अहो साधु उक्तम्। मित्राणि, अग्रे सरामः सम्प्रति प्रसंग प्रभागं प्रति, यत्र लयतालपूर्वकं श्री हरिशरणाष्टकं प्रस्तौति अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। ध्येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणम् मम दीनबन्धो। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलम् विपुलं बलं वा सन्दृश्यते न किल कोऽपि सहायको मे तस्मात् त्वमेव शरणम् मम दीनबन्धो। अहो सुमधुरा वन्दना। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकीः वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी सुषमा कुमारी। राष्ट्रिय अन्वीक्षण अभिकरणेन बहुषु प्रदेशेषु पॉपुलर फ्रंट ऑफ इंडिया सम्पृक्त परिसराः अन्वीक्षिताः। प्रधानमन्त्री नरेन्द्र मोदी टोक्यो नगर्यां जापान देशीय पूर्व प्रधानमन्त्रिणः शिंजो आबे इत्यस्य अन्तिम संस्कारे भागं गृहीतवान्। उत्तरप्रदेशे विधानमण्डलस्य प्रवर्तमान प्राग्रिट सत्रे प्रथमवारं महिला दिवसः आमानितः। राष्ट्रिय स्वयंसेवक संघस्य प्रमुख संचालकेन मोहन भागवतेन नवदिल्ल्यां मस्जिद मदरसा स्थलयोः यात्रा कृता। प्रधानमन्त्री अक्टोबर मासे देशे 5G एतस्याः सेवायाः शुभारम्भं विधास्यति। प्रधानमन्त्रिणा उक्तं यत् आगामिषु कालेषु बद्रीनाथ केदारनाथ सदृशानां धार्मिक स्थलानां दर्शनाय भक्तानां संख्या द्विगुणिता भविष्यति। निर्वाचन आयोगस्य दलमेकम् आगामि विधानसभीय नैर्वाचनिक सज्जाम् अन्वीक्षितुं हिमाचल प्रदेशीय यात्रायां वर्तते। श्रुताः अस्माभिः साप्ताहिक्यः वार्ताः। मान्याः श्रोतारः, अद्य ज्ञान विज्ञानाख्ये साक्षात्कार प्रभागे
अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते दिल्लीस्थे श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये प्राचार्याः सुख्याताः वैदिक विद्वांसः डॉक्टर सुन्दर नारायण झा महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुनील जोशिना साधितेन संवाद माध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति डॉक्टर झा वराणां विचारान्। महर्षि बादरायण व्यास सम्मानेन सम्मानितः वैदिक विद्वान् डॉक्टर सुन्दर नारायण झा वर्यः अस्ति आकाशवाण्याम् अस्माकम् अतिथिः अद्य। स्वागतवचोभिः अभिनन्दनं क्रियते आचार्य भवताम् अत्र। धन्यवादः। स्वागतम् अत्र भवताम् समेषां विद्वत्तल्लजानां विदुषाम् ये अत्र आकाशवाण्याम् मम वाणीं शृण्वन्ति तेषां सर्वेषाम्। आचार्य, साम्प्रतम् अशेषे देशे जनाः पितृश्राद्ध कर्मणि सन्ति निरताः। धर्मशास्त्रीय दृष्ट्या किमर्थम् एतत् सर्वेभ्यः मनुष्येभ्यः आवश्यकम्? साधु, समुचितः प्रश्नः भवता कृतः। महोदय, शतपथ ब्राह्मणादिषु श्रौत ग्रन्थेषु जायमानो हवै ब्राह्मणः त्रिभिः ऋणैः ऋणवान् भवति इति उक्तं वर्तते। तत्र ये जनाः अस्मिन् भूतले मातुः गर्भात् उत्पन्नाः भवन्ति तेषाम् उपरि त्रीणि ऋणानि भवन्ति एव स्वाभाविकरूपेण। पितृऋणम्, ऋषिऋणम्, देवऋणम् च। तैः ऋणैः अनृणाः ये भवितुम् इच्छन्ति तेभ्यः जनेभ्यः एतत् सर्वं कर्म कर्तुम् शास्त्राणि उपदिशन्ति। यथा पितृऋणान् मुक्तये पैतृक कर्म श्राद्धादि कर्म कर्तुम् शास्त्राणि उपदिशन्ति। ऋषि ऋणेभ्यः मुक्तये वेदानाम् अध्ययनम् अध्यापनम् च उक्तं वर्तते, विहितं वर्तते। देवऋणान् मुक्तये देव कार्यं यज्ञादि कार्यं यज्ञानुष्ठानादि कार्यं कर्तुम् आदेशः शास्त्रं ददाति। अतः पितृश्राद्ध कर्म करणेन पितृऋणान् मुक्तिः भवति इति सुनिश्चितम्। तस्मादेव कारणात् सम्पूर्णेऽपि विश्वमण्डले ये केऽपि मनुष्याः सन्ति ते सर्वे पितृऋणान् मुक्तये श्राद्धादि कार्याणि कुर्वन्ति। तत्र ये जनाः एवं चिन्तयन्ति यत् अस्माकं पितरः तु शरीरं विहाय परलोकं गतवन्तः, इदानीं साक्षात् न सन्ति, तर्हि अस्माभिः यत् पदार्थं तस्मै दीयते पिण्डादिकं तत् ते प्राप्नुवन्ति न वा इति प्रश्नः तेषां मनसि भवति। महोदय, यत् कर्म गुप्तं भवति, रहस्यात्मकं भवति, आध्यात्मिकं भवति, तत् कर्म भौतिक रूपेण अस्माकं समक्षं दृष्टं न भवति। अदृष्ट फल प्राप्तये एतत् सर्वं कार्यं क्रियते। यथा देवादीनाम् अनुष्ठानं क्रियते, देवाः प्रत्यक्ष रूपेण अस्माकं समक्षं भवन्ति न वा भवन्ति इति अनुभवगम्यो भवति। यतोहि देवाः तु सर्वत्र विद्यन्ते, सर्वव्याप्ताः सन्ति, परन्तु सर्वव्यापकस्य देवस्य अदृष्ट रूपेण यत् कर्म क्रियते तस्य कर्मणः फलम् अस्माभिः लभ्यते, तेन बुध्यते, अनुमीयते यत् एतत् कर्मणा अस्माकं कल्याणं जातम्, एतत् कर्मणा अस्माकं कल्याणं न जातम् इति ज्ञानं भवति। आचार्य, वैदिक वाङ्मये शास्त्र विहितानि आचार विचार पराणि यानि सन्ति तत्त्वानि किमर्थं शैथिल्यं भजन्ति आधुनिके युगे? किं कारणं मनुते भवान्? भवन्तः जानन्त्येव यत् आधुनिकः युगः भौतिको युगः वर्तते, वैज्ञानिकः युगः खलु। ये आधुनिकाः वैज्ञानिकाः सन्ति ते पदार्थ वैज्ञानिकाः सन्ति। आध्यात्मिक विषयाणाम् उपरि तेषां श्रद्धा तथा न भवति। तादृशाः एव अस्माकम् अस्मिन् विश्वे ये जनाः इदानीं वर्तन्ते ते सर्वेपि भौतिकाः, भौतिक शरीरधारिणः भौतिकाः सन्ति। ते सर्वं समक्षं द्रष्टुम् अभिलषन्ति। यदा ते पितृकर्मादीनाम् आचरणं कुर्वन्ति तदानीं ते चिन्तयन्ति यत् मदीयाः पितरः अत्र समक्षं विद्यमानाः न सन्ति, अतः कथम् अस्माभिः कृतं कर्म तेषां प्रति गच्छति इति तेषां मनसि प्रश्नः भवति। एतेषां प्रश्नानां समाधानाय शास्त्राणि एव अस्माकं शरणं। शास्त्रशरणं यदा वयं गच्छामः तदानीमेव एतेषां प्रश्नानां समुचितानि उत्तराणि अस्माभिः लभ्यन्ते। अतः कथनस्य तात्पर्यम् इदं वर्तते यत् अस्मिन् संसारे
पितृऋणात् मुक्तये पैतृक कर्म श्राद्धादि कर्म आवश्यकम अस्ति सर्वेषां मनुष्याणां कृते। अतएव तर्पणादिकं पिण्डदानादिकं श्राद्धादिकं पार्वणादिकं अस्माभिः सर्वैरपि कर्तव्यमेव अनुष्ठेयमेव। परन्तु जनाः मनः शैथिल्यात् कार्याधिक्यात् अन्यमनस्क भूतत्वात् एतत् कर्म कर्तुं तथा प्रवृत्ताः न भवन्ति। एतदेव कारणम् अहं मन्ये तत्र जनानां मनसि प्रश्नाः भौतिकरूपेण ये भवन्ति तेषाम् उत्तराणि तेषां समक्षं न भवति, तथा च तादृशी व्यवस्था तेषां पार्श्वे न भवति, उतवा तेषां मनसि तादृशः संकल्पो न विद्यते यत् अस्माभिः किमपि कर्तव्यमिति। आचार्य, यदा आधुनिकाः जनाः पाश्चात्याभिमुखिनो दृश्यन्ते तदा कथम् अस्मदीयं शास्त्र संरक्षणं भवितुम् अर्हति चिन्तायाः विषयः अयम्। अतः केन प्रकारेण युवजनाः प्रेरयितव्याः? अस्माकं वैशेषिक दर्शनस्य मूर्धन्येन विदुषा भगवता कणादेन धर्मस्य लक्षणम् एवं कृतम् यतोऽभ्युदय निःश्रेयस सिद्धिः स्वधर्मः। येन कर्मणा अस्माकम् अभ्युदयः भवति निःश्रेयस सिद्धिश्च भवति तत् कर्म अस्माकं धर्म अस्ति। अतः ये युवजनाः धर्मं प्रति श्रद्धाधानाः न सन्ति, केवलं भौतिकीम् उन्नतिम् अभिलषन्ति, ते जनाः अधिकं धनं प्राप्तये पाश्चात्याभिमुखाः भवन्ति। ये पाश्चात्याभिमुखाः भवन्ति ते धनं तु पर्याप्त मात्रायां प्राप्नुवन्ति, परन्तु तेषां निःश्रेयस सिद्धिः भवति न वा भवति इत्यस्मिन् विषये अस्ति प्रश्नः। अस्य प्रश्नस्य समाधानाय एवं वक्तुं शक्यते यत् सर्वेषां कल्याणम् एव अस्माकं शास्त्राणां लक्ष्यं वर्तते। यतो हि शास्त्रेषु सर्वत्र बहुवचने प्रयोगः वर्तते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःख भाग् भवेत्। सर्वे भवन्तु सुखिनः, सर्वे सुखिनः सन्तु। सुखं द्विविधम्, भौतिकं सुखम् आध्यात्मिकं सुखं च। भौतिकं सुखं तु धनेन प्राप्तुं शक्यते, परन्तु आध्यात्मिकं सुखं धनेन प्राप्तुं न शक्यते। केवलम् आध्यात्मिक सुखोपलब्धये यज्ञादीनाम् अनुष्ठानादीनां देव पितृ ऋषि कर्मणाम् आचरणम् आवश्यकं भवति। तस्यां दिशि ये आधुनिकाः युवजनाः सन्ति तेषां तादृशी प्रवृत्तिः न भवति इति अस्ति प्रश्नः। अतः अहं मन्ये यत् विद्यालयस्तरे महाविद्यालयस्तरे ये पाठ्यक्रमाः संलग्नाः सन्ति तेषु पाठ्यक्रमेषु तादृशाः पाठाः अवश्यमेव भवेयुः, येषाम् अध्ययनेन बाल्यकालादेव तेषां मनसि तादृशः संस्कारो भवेत् येन ते शास्त्राध्ययने प्रवृत्ताः स्युः। एतदर्थं पाठ्यक्रमेषु तादृशी कथा भवेत्, तादृशः पाठः भवेत्, तादृशानि सूक्तानि स्युः येषाम् अध्ययनेन तेषां मनसि शास्त्राध्ययने प्रवृत्तिः स्यात् इत्यहं मन्ये। धन्यवादः। आचार्य, धन्याः वयं गृहीतमस्माभिः ज्ञानामृतं सदुपदेशश्च भवतां वैदिक संस्कृति परिनिष्ठया गिरा। अस्मै संवादाय पुनः हार्दाः धन्यवादाः। धन्यवादः। जयतु भारतम्, जयन्तु वेदाः। डॉक्टर सुन्दर नारायण झा महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृत समाराधकाः, आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति पुरुषोत्तम शर्मा। दिल्लीस्थ श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालये गुरुवासरे दीक्षारम्भः छात्राभिप्रेरणा कार्यक्रमः समायोजितः। छात्रेभ्यः अनुशासनात्मकोद्बोधनाय दिल्ल्यारक्षिबलस्य उपायुक्तः तनु शर्मा स्वीय विचारान् प्रकटितवती। सद्य एव आयुर्वेद दिवसावसरे आयुष मन्त्रालयेन अखिल भारतीय आयुर्वेद संस्थाने विशिष्ट कार्यक्रमः समायोजितः। अस्मिन् कार्यक्रमे केन्द्रीयायुष मन्त्री सर्वानन्द सोनोवालः अवोचत् यत् प्रशासनेन अयं कार्यक्रमः जनान्दोलनत्वेन सञ्चालयितुं प्रयासाः विधीयन्ते, येन सम्पूर्ण देशे आयुर्वेदस्य प्रचारः व्यापकरूपेण भविष्यति।
काशी विद्वत् परम्परायाः संवाहकः काशी विद्वत् परिषदः अध्यक्षः पद्मश्रीः आचार्य रामयत्न शुक्लः पञ्चताङ्गतः। संस्कृतोत्थानाय निरतस्य आचार्यस्य निधनेन संस्कृत जगति शोकलहरी प्रसृता। अयि रसिकाः श्रोतारः, अद्य बाल मनोवल्लरी प्रभागे मम सहयोगिनी साधना शर्मा प्रस्तौति रुचिकराम् एकां कथाम्। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति कुशलः वृद्धः। एकः वृद्धः आसीत्। सः क्षुधितः आसीत्। समीपे एकः आम्रवृक्षः आसीत्। वृक्षस्य समीपम् अगच्छत्। वृक्षे अनेकानि फलानि अपश्यत्, किन्तु अचिन्तयत्, अहो, अहम् वृद्धः, मम शरीरे शक्तिः नास्ति। वृक्षः उन्नतः अस्ति, कथम् उपरि गच्छामि, कथम् फलं प्राप्नोमि। उपरि वानरः अपि आसन्। वृद्धः एकम् उपायम् अकरोत्। सः पाषाणखण्डान् स्वीकृत्य अक्षिपत्। वानराः कुपिताः अभवन्। कुपिताः सन् तेऽपि फलानि अक्षिपन्। वृद्धः तानि फलानि स्वीकृत्य सन्तोषेण अखादत्। अतएव बालाः, उपायेन सर्वं सम्भवम्। ओ, रुचिकरा ज्ञानप्रदा च बालकथा। मान्याः श्रोतारः, अग्रिमः प्रभागः अस्ति एकं भारतं श्रेष्ठं भारतम्, यत्र मम सहयोगिनी मुदिता वेतालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिन्दी गुजराती भाषा संगमम्। प्रथमं वाक्यमस्ति अस्माकं संविधानेन अस्मभ्यं 6 मौलिकाधिकाराः प्रदत्ताः। पहला वाक्य है हमारे संविधान ने हमें 6 मौलिक अधिकार दिए हैं। गुजराती में आपना बंधारणे आपणे 6 मूलभूत अधिकारो आप्या छे। द्वितीयं वाक्यमस्ति संविधानस्य तृतीये भागे 12तः 35 पर्यन्तानुच्छेदाः मौलिक अधिकार संबद्धाः सन्ति। दूसरा वाक्य है संविधान के भाग 3 में 12 से 35 अनुच्छेद मौलिक अधिकारों से संबंधित है। गुजराती में બંધારણના ભાગ 3માં કલબારથી 35 મૂળભૂત અધિકારો સાથે વ્યવહાર કરે છે। તૃતીય વાક્યમસ્તિ મૌલિકાધિકારાः संयुक्त राज्य अमेरिकायाः संविधानात् स्वीकृताः। तीसरा वाक्य है मौलिक अधिकारों को संयुक्त राज्य अमेरिका के संविधान से लिया गया है। गुजराती में संयुक्त राज्य ऑफ अमेरिकाना બંધારણમાંથી मूलभूत अधिकारो लेवामां આવ્યા છે। चतुर्थं वाक्यमस्ति मौलिकाधिकाराः समाजं प्रशासनं च व्यक्तिगत स्वतंत्रतायाः अतिक्रमणात् वारयन्ति। चौथा वाक्य है मौलिक अधिकार समाज या सरकार द्वारा व्यक्तिगत स्वतंत्रता का अतिक्रमण करने से रोकते हैं। गुजराती में मूलभूत अधिकारो समाज अथवा सरकारा द्वारा व्यक्तिगत स्वतंत्रताना अतिक्रमणने अटकावे छे। पंचमं वाक्यमस्ति मौलिकाधिकारैः साकम् अस्माकं मौलिक कर्तव्यानि अपि सन्ति। पांचवा वाक्य है मौलिक अधिकारों के साथ हमारे मौलिक कर्तव्य भी हैं। गुजराती में मूलभूत अधिकारोनी साथे आपणी मूलभूत फरजो पण छे। धन्यवादाः। मित्राणि, इदानीम् आन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपयानां घटनानां स्मरणं क्रियते। सेप्टेम्बर मासस्य 29 दिनाङ्के आसीत् विश्वप्रसिद्धस्य वैदिकविदुषः श्रीपाद दामोदर सातवलेकर वर्यस्य जन्मदिवसः। अस्मिन्नेव दिने आसीत् भारतीय शास्त्रीय संगीत मर्मज्ञस्य पण्डित विष्णु नारायण भातखण्डे वर्यस्य पुण्यतिथिः। सेप्टेम्बर मासस्य 20 दिनाङ्के आसीत् स्वातन्त्र्यवीरस्य समाजोन्नायकस्य अखिल विश्व गायत्री परिवारस्य संस्थापकस्य संरक्षकस्य च पण्डित श्रीराम शर्माचार्यस्य जन्मदिवसः। सहृदयाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रमविषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति संस्कृतसाप्ताहिकी SANSKRITSAAPTAAHIKEE
radio@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत्तावत् मङ्गलम्। जयतु संस्कृतम्, जयतु भारतम्।